ओम श्रीं ह्रीं क्लीं सौः सर्वभावनवरधरासौ क्लीं ह्रीं ह्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा खलनीं सौः सकलाह्रीं श्रीं नृत्यप्रियो नृत्यनर्तो नर्तक सर्वलालसहमाघोरतपस्सुरो नित्यानि होनिरालय स्वाहा ओम श्रीं ह्रीं क्लीं सौः सर्वभावनवरधरासौ क्लीं ह्रीं ह्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा खलनीं सौः सकलाह्रीं श्रीं सहस्रहस्तो विजयो सायुधीन्द्रतः अमर्ष्णमर्ष्णात्मा कामनासखा ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं ह्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं दर्शयाकाभरिचा सुसाहमज्म सदा तेजोपहरिबलः मुक्तोऽर्थो निजोबरः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं ह्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं गंभीरगंभीरबलवानः गुरोदर्पोञ्चक्रोदोक्षकन्न सुधुस्वाहा ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं ह्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकरणं श्रीं सुधीष्णदशरथ्यो महाकायो महारणः विश्वक्सेनोरेख्योऽसं योगविद्वानः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं ह्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं देशनामश्चर्यस्य सहायकर्मकालोत्तुष्टुप्रसाद्वैज्ञो समुद्रो प्रसामकः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं ह्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं उतासन सहायस्य प्रशान्तात्मा उग्रतेजा महातेजा यज्ञो अभिषेकालवित्तो ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं ज्योतिषामणिं सिद्धेश्वरविग्रहे च सिखिमण्डे जाली मृत्योमृत्योबलिः स्वाहा ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकरणं श्रीं वैष्णवः प्रजापतिताली केलिकाल त्रिकण्टकः नक्षत्र विग्रह त्रियोगमः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं प्रजापतिस्तुभौभागसर्वतोमुखः विमोचन सुशरण हिरण्यकवचोद्भवः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं मेघजोबलधारिचा मिहिचाली सुतसुधा सर्वतोरि विनोदी च सर्वाच्च परिग्रहः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं ज्ञानरूपभावसे ग्रहमालये तरंगयुक्तोत्तरिदशः कालभृत् सर्वकर्मबन्ध विमोचनः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं श्रीं ह्रीं ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं बन्धुनस्तश्रीन्द्राणां दिशि त्रिनाथः शान्त्यप्रसादरवास्वरसादृशेविधः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं ओम प्रस्कंदनो भागश्चातुर्योग्यवाकुतु सर्वा सर्वचारी दुर्वासवासोमरः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकरणं श्रीं हेमो यमगुरुज्ञो सर्वधारी धरोत्तमः लोहिताट्टुहाट्टुविजाट्टुसारदः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकरणं श्रीं संग्रहोणकृता सर्वजगन्निवासनः मुख्योमुख्यस्यादिः च काली सरकावतः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकरणं श्रीं सर्वकालप्रसादस्य शुभलो बलरूपभृतो सर्वकामप्रदस्य वा सर्वतः सर्वतोमुखः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं आकाशसररूपस्यानुपातो विशेषकः रौद्ररूपं सरादित्यो भूरिस्मे सुवच्छे ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकरणं श्रीं सुवेगो महावेगो मुनवेगो निशाचरः सर्वाश्रियावस्य उपदेशगुरोग्रहः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं मुनिरात्मा निरालोप समग्रस्य सहस्रतः बलक्षीजबलक्षुरुविजातित्वसामदेव ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकलाह्रीं श्रीं उन्मादो भद्रकामवीस्तोर्तगुरोहिषः वामदेवस्य वामस्य प्राक्दक्षिणमुदगमकः ओम श्रीं क्लीं सौः शरवण भवापणवरसरासौ क्लीं ह्रीं श्रीं ओम स्वाहा ओम ऐं कैलह्रीं क्लीं मासा करणं सौः सकरणं श्रीं सतियुगमहारुष्य
सिद्धार्थ सिद्धसाधका वृक्षोपचापनो द्रव्या ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलारीं त्रीं महासीनं सागस्याष्टभागवामधे वज्रहस्तस्य विष्णुमो जमो समरेव च ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलारीं त्रीं वृत्तावृतकरस्तरुदुबुधुलोचनः वाचस्पत्यो वाचास्त्रनित्यमास्त्रदुभुजितः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलारीं त्रीं ब्रह्मचारिणी विचारी सर्वचारी विचारविद्वो ईशान ईश्वर कालो निशाचारी विनाकवृत्तो ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलारीं त्रीं निमित्तस्य निमित्तश्च नंदी नांदी करोरी नंदीश्वरस्य नंदीचारणं करोणन्तवर्तनः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलारीं त्रीं मघारिणी तिजा कालो ब्रह्मा महाचतुर्मुखो महालिंगोच्चारलिंगो तदेव च ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं लिंगार्जटुसुरार्जटोयुगार्जटुयुगापः बीजार्जटुबीजकर्ताचात्मार्गतोबलः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं विद्यासकल्पस्य गोधूमोदरिसागरः दंभो वदंभो वैदंभो स्यौसकरकले ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं लोककर्ता सुपदी महाकर्तारोषधः अक्षरं परमं ब्रह्म भगवान् सिक्तेव च ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं निधिविनाशुद्धात्मा सुतमान्यागतागतः बहुप्रसाद सुप्रोदप्रोद भित्रयितो ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं वेदकारो मंत्रकारो विद्वान् परवर्तनः महामहिमाच्यमः गुरुवशीकरः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं अग्निस्वलो वतदोम्रो उदावहे वृषभसंकरो नित्यमुच्चस्वीतमुकेतनः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं नीलसदामृतस्यासुपनो निर्वग्रहः स्वस्तिदास्वस्तभावश्चावघीवक्रोणपुष्पः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं उत्सङ्गच्च महागच्च महाकर्मपरायणः कृष्णवर्णस्फुल्लश्च इन्द्रियं सर्वदेहिनाम् ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं महापादो महास्तो महाकायो महायशः महामूर्धा महामत्रो महानेत्रो निशालयः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं महान्तको महाकरुणो महोष्टच महानोः महारसो महामुग्रीवः श्मशानवः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं महावृक्ष महारसमन्तरात्मकालयः लम्बरोलमतुष्टस्य महामयपयोनिधिः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं महादुष्टो महादुष्टो महाजमो महामुखः महारको महारुमो महाकेशो महाजडः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं प्रसन्नस्य प्रसादश्च प्रत्योगिसाधनः स्नेहो स्नेहश्च महामनिः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं उच्चकारोष्ठेतोर्णो वायुवाहः गंडली मेरुदामाचाधिवाधिपतिरिव च ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं गुरुब्राह्मणतीर्थामीस्व ऋक् सामित्रेक्षणः यजुपादभुजो विजयप्रकाश जगमां सदा ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं अमोघार्थप्रसादश्च अभिगम्य सुदर्शनः उपकारप्रिय सर्वः कनकः काञ्चनचिवः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं क्लीं मस्सा करुणं सौः सकलाहरीं त्रीं नाभिनन्दकरोपः पुष्करः स्तवदस्रः द्वादशस्त्रास्त्रो सद्योग्यो समाहितः ओम त्रीं क्लीं सौः शरवण भावनवरसरासौ क्लीं क्लीं त्रीं ओम स्वाहा ओम ऐं कैलरीं
ग्लीमासा करणं समूह सकरणं त्रिं नक्तंगलस्य घनस्य मकरः कालपूजितः सकलोकघनस्य भूतवान् सारथि ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं अस्मास्य स्फूर्तं स्फूर्तोद्रुमणः लोकमाल सदालोका महात्मा सर्वपूजितः ओम त्रिं क्लीं समूह न सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं शुक्लतर शुक्लसंपन्नो शुचिबोधो ऋषेविदः आश्रमस्थ क्रियामस्तो विश्वकर्मामतिर्वरः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं सालसक समृष्टं जानो सुनिचिरः कपिला कंससक्राय चौब्रोभरः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं गन्धर्वो ताराट्यो सुविज्ञयः सुशारदः वृषभायो दिवो अर्कारि सुवातवः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकलानं त्रिं तमविड महाकृतो वर्धनेतो जलेस्यः उग्रो वंशकरो वंशनादिनिदितः ओम त्रिं क्लीं समूह न सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकलानं त्रिं सर्वाङ्गरूपमायवि सूर्योर्लोलहमन्द्रमन्दकृताय सुमान्त्रिविमोचनः ओम त्रिं क्लीं समूह ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं सयज्ञारि सखमारि महादोषो महायुधः भूतानन्ता सर्वा शंकर चंद्रशेखरः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं अमरेश महादेवो विश्वदेवो सुरार्यः हेरुद्रनामच्छाचेकितारो ऋषभः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं अजेकवाचकपालि त्रिशङ्कुरचितस्य भाधनम त्रिधूमकेतुस्कन्दो विश्रवणो तदस्वा ओम त्रिं क्लीं समूह न सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकलाघ्रीं त्रिं धाता शुक्रस्य विष्णुस्य मित्रस्वस्ता ध्रुवोदरः प्रभासर्गावयोर्यमासवितार्भिः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं वृषङ्गस्य विधाता च मानदाता भूतभावनः विभोर्विभावि च सर्वकामगुणापहः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकलाघ्रीं त्रिं मत्तनाभो महागर्भो चन्द्रमुक्तो नीलो अनलः अलवां शोभजातश्च पुराणः मुञ्चन्त्री ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं गुरुकर्ता कृपासी गुरुभूतो गुणोषधः सर्वास्य गुरुचारी सर्वेषां प्राणिनां मध्ये ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं देवदेव सकाशतो सत्सतरत्नस्तु गिरास्कृपच्च हेमोद्गिरिसं श्रियः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं कोलहारे कुलकर्ता मोहिच्छा बहुप्रदा वाणिज्यो वर्तको बहुल चंद्रचतः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकलानं त्रिं सारक्रियो महाशक्रोणो चमोषधासिद्धार्थकालिसिद्धार्थे चन्द्रव्याकरणोत्तरः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकलानं त्रिं सिंहनाथ सिंहदौष्टो सिंहक सिंहानः प्रभावत्मा जगत्कालः कालोलकितस्रो ओम त्रिं क्लीं समूह न सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं साराङ्गुणं चक्राङ्गः केतुमाली समानः भूतालय भूतपति महारत्रामणितः ओम त्रिं क्लीं समूह न सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकरणं त्रिं वर्ततसर्वभूतानां नैलेस्योभवः भोगसंयातोश्च गोचरः प्रणतारणः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा कहलानीं समूह सकलानीं त्रिं धृतमानपद्मार्दच्चः सत्कुरुतचिकातपः गोपालिगोत्रिगोपगोचरो श्रोरे ओम त्रिं क्लीं समूह सर्व ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं क्लीमासा करणं समूह सकलाघ्रीं त्रिं हिरण्यभवस्नागुहाबलः प्रवेशकः प्रकृष्टः महर्षोचितकामचितेन्द्रियः ओम त्रिं क्लीं समूह सर्वणोभा प्रवर्तरासो क्लीं क्लीं त्रिं ओम स्वा ओम एं के इलरिं
क्लीं आसाकरणीं सौः सकरणीं क्लीं गान्धारस्वास्य तपसक्तो नृत्यनरः महागितो महार्च्योऽप्सरो प्रसीदतः ॐ त्रीं क्लीं सौः शरवणभवा बडवरसरासौ क्लीं ह्रीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलह्रीं श्रीं महागितो महादुतः अनेक सालचरचरः आवेदनीय आवेशः सर्वकर्ण सुखापः ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं ह्रीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं तोरण तारणोवतः परिधिपतिकेसरः संयोगोत्तरोत्तरगुणाधिकः ॐ त्रीं क्लीं सौः शरणभावनवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं नित्यात्मा सहायश्च देवासुरपतिः पतिः युक्तश्चित्तवास्य देवो दिवसपर्वणः ॐ त्रीं क्लीं सौः शरणभावनवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं आषाढश्च सुषाढश्च दुर्वोधरणोरः बुभ्रावर्तमानिक्योस्त्रे सुमहापदः ॐ त्रीं क्लीं सौः शरवणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं चिरुहारिमुच्च सर्वलक्षणरक्षताक्षस्त्रयुज सर्वयोगी महाबलः ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं स्वाम्नयः शेरदेवो महारथः नित्यो जीवनं त्रोस्वाट्टोपुगर्गसः ॐ त्रीं क्लीं सौः शरवणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं नत्वप्रभुतरत्नाङ्गो महार्णविमानवित्तमूलविसारवृत्तो यक्तां यत्तदपोनिधिं ॐ त्रीं क्लीं सौः शरवणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं नत्वप्रभुतरत्नाङ्गो महार्णवित्तमूलविसारवृत्तो यक्तां यत्तदपोनिधिं ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं आरोहणोदृश्चासीनधारी महायसहासेनाकल्पो महाकल्पो योगो योगगुरोरिः ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं योगरूपो महारूपो महानागो वनोवतः न्याय निर्माणपदः पंडितलोच महा ओम त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ओम त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ओम ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं बहुमानो महामालो शशिर सुलोचना विस्तारो लवणकुपः श्रीगो सरोदयः ओम त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ओम ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं त्रिनेत्रस्य विष्णाङ्गो मणिवित्तो जटाधरः बिंदु विसर्गसुमुखः शर सर्वायुधस्सः ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं निवेदनसकाजितः सुखां धर्महाधनुः गन्धपालचिकुमारोत्थान सर्वकर्मणां ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं मान्दारो गुणावयो सकल सर्वलोचनः धनस्थानः करस्थाने वृत्तसिंहासनम् ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं चतुरं सुचित्रविख्यातो लोक सर्वाश्रये क्रमः मुण्डो विरूपो विकृतो दण्डी गुण्डी विकुर्वणः ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं हर्याक्षः कदमो वज्रे शतजन्म सहस्रवात् सहस्रमूर्धा देवेन्द्रो सर्वदेवयातो ॐ त्रीं क्लीं सौः शरवणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रीं सहस्रबाहु सर्वाङ्गः शरण्य सरलोकृत पवित्रं त्रिगुरुमन्त्रः कनिष्ठ कृष्णविग्रहः ॐ त्रीं क्लीं सौः शरवणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं ब्रह्मदण्ड विनिर्माता सतिग्रीवासिकमानन्दकल्पो महाकल्पो ब्रह्मगर्भो जलोत्तमः ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं गवस्ते ब्रह्म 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 ब्राह्मणो ध्यानं ध्रुवो एकात्मा त्रिक्मदेजाक्षीं भव ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकरणीं त्रिमूर्तिरात्मा वसुधे अंतर्वामनोज भाचन्द्री पुत्राणप्रोसृपोत्रणोदृढः ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं कटिकारभासक्रीं नीलमौलिकलाकुटुमापतिमाकान्तो जाग्निभिः भृगुमाधवः ॐ त्रीं क्लीं सौः शरणभवा बडवरसरासौ क्लीं क्लीं श्रीं ॐ स्वा ॐ ऐं कैयलह्रीं क्लीं आसाकरणीं सौः सकलाहरीं त्रीं पुरोवराहोर्ध्वरीं महासुरः
महाप्रसादोतमनः शत्रुः श्वेतपिङ्गलः ओम श्रीं ह्रीं क्लीं सौः सर्वभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं प्रीतात्मा परमात्मा च प्रीतात्मा प्रधानतत्त्व सर्वपार साम्राज्यो धर्मसदारुणवरः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं चराचरात्मसूक्ष्मात्मा अमृतो गो वृषेश्वरः सत्यक्षुत्रादित्यो विवस्वान् सुतो अमृतः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं व्यासर्गसिंहयोस्तारपरियोर्धावतु समस्तमसः भट्टन्या समापनः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलाहरीं श्रीं कलाकाष्ठालमहर्ताः क्षपाक्षराहं स्पृक्चतुर्मृजापि लिङ्गमाज्यं शूनेर्कमः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं सतसत्यक्तमव्यक्तापितामतापितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टवम् ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं निर्माणप्रतिनिधिभा ब्रह्मलोकपरागतिः देवासुरनिर्माता देवासुरपरायणः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं देवासुरविरोधिभो देवासुरनमस्कृतः देवासुरमहामत्तो देवासुरगणाश्रियः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादेवो देवऋषि देवासुरवरप्रदः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलाहरीं श्रीं देवासुरेश्वर विश्वदेवासुरमहेश्वरः सर्वदेवमयाज्ञो देवतात्मसमूहः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं उत्पत्तिविक्रमोविद्यो वीरजो नीरजो ब्रह्मईट्यो स्त्रीस्वरव्यग्रो दिवसमो नरऋषभः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं विबुधोपरसूक्ष्मो सर्वदेवतमोमयः सुयुक्तो समरौचरोपमानं प्रभुभ्यः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं गुहाकान्तो निजसङ्गः पवित्रं सर्वपावनः शृङ्गे शृङ्गप्रियो बभ्रुवो राजराजो निरामयः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं अभिरामसुरगणो विरामसुरसादरः ललाटाक्षोंसदेवो हरिणो ब्रह्मच्युतः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलालीं श्रीं सवरणं जीवाणि वेन्द्रिवृत्रः सिद्धार्थ सिद्धहोतार्थो अचिन्त्य सत्यव्रत शुचिः ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलाहरीं श्रीं वरदादिभावरं ब्रह्म भक्तानुकनिकारकमुक्तिश्च श्रीमान् श्रीवर्धनो जगतो ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम ऐं कैयैलह्रीं क्लीं मासा कालालीं सौः सकलाहरीं श्रीं स्वाहा ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा ओम श्रीं क्लीं सौः शरवणभावनवस्रासो क्लीं ह्रीं क्लीं ओम स्वाहा।